प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्यपरान्तर्जालीय माध्यमेन प्रायः 1,70,000 नवनियुक्तजनेभ्यः नियुक्तिपत्राणां वितरणं करिष्यति। प्रधानमंत्री कर्मयोगी प्रारम्भ इत्यस्य शुभारम्भमपि करिष्यति। गुजरात राज्ये प्रथमचरणस्य विधानसभा निर्वाचन प्रचाराभियानं सजवं प्रवर्तते। भाजपेति दलस्य राष्ट्रियाध्यक्षः जेपी नड्डा, केन्द्रीय गृहमन्त्री अमित शाहः च राज्ये निर्वाचनसभाः सम्बोधयिष्यतः। अन्यदलानां नेतृभिः अपि प्रचाराभियानं तीव्रीकृतम्। रक्षामन्त्री राजनाथ सिंहः अद्यारभ्य कम्बोडियायाः स्वद्विदिवसीय यात्रायां प्रथमवारं भारत आसियान रक्षामन्त्रिणाम् उपवेशनस्य सह अध्यक्षतां करिष्यति। भारत आसियान सहमतिं वर्धयितुं विभिन्नविषयेषु भविष्यति चर्चा। इंडोनेशियायां भूकम्पकारणात् 62,100 जनाः मृताः, शतशः जनाः च व्रणिताः, 13,000 जनाः विस्थापिताः। विदेशमन्त्री डॉक्टर एस जयशंकरः दुःखं प्रकटितवान्। फीफा पादकन्दुक विश्वचषक स्पर्धायाः द्वितीयदिनस्य प्रथमे द्वन्द्वे इंग्लैण्डदलेन ईरानदलं 6-2 इति अंकान्तरालेण पराजितम्। नीदरलैण्डदेशः इत्यनेन सेनेगल दलं 2-0 इति अंकैः पराजितम्। भारत न्यूजीलैण्ड देशयोर्मध्ये तृतीयः अन्तिमश्च T20 क्रिकेट द्वन्द्वः अद्य भविष्यति। अस्यां श्रृङ्खलायां भारतं 0-1 अंकेन अग्रत्वं भजते। अभिवादये, अहमस्मि सत्यप्रिया। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्यपरान्तर्जालीय माध्यमेन प्रायः 1,70,000 नवनियुक्तजनेभ्यः नियुक्तिपत्राणां वितरणं करिष्यति। अस्मिन् अवसरे प्रधानमंत्री एतान् जनान् अपि सम्बोधयिष्यति। देशे 45 स्थानेषु नवनियुक्तकर्मिभ्यः नियुक्तिपत्राणां प्रतिलिपयः स्थापयिष्यन्ते। आजीविका सृजनाय सर्वोच्च प्राथमिकतां दातुं प्रधानमन्त्रिणः प्रतिबद्धतां पूर्णकरणदिशि इदम् आजीविका मेलकम् एकं महत्वपूर्णं पदक्षेपं वर्तते। अस्मिन् वर्षे अक्टोबर मासे 75,000 नवनियुक्तानां जनानां कृते आजीविका मेलकस्य अन्तर्गतं नियुक्तिपत्राणि प्रदत्तानि आसन्। प्रधानमन्त्री कर्मयोगी प्रारम्भ इत्यस्य शुभारम्भमपि करिष्यति। विभिन्नेषु प्राशासकीय विभागेषु सर्वेषां नवनियुक्तानां कृते एषः आभासीय प्रवेशपाठ्यक्रमः अस्ति। अस्मिन् लोकसेवकेभ्यः आचारसंहिता, कार्यस्थले नैतिकता, सत्यनिष्ठा, मानवसंसाधननीतयः च सम्मिलिताः सन्ति। एते कर्मिणः ज्ञानं, कौशलं, योग्यतां च वर्धयितुम् अन्यपाठ्यक्रमाणाम् अवसरः अपि प्राप्स्यन्ते। गुजरात विधानसभा निर्वाचनस्य द्वितीयचरणस्य 93 आसनेषु 75 आसनेभ्यः भाजपादलस्य नेतारः नैकाः जनसभाः सम्बोधयिष्यति। अस्मिन् अवधौ 15 केन्द्रीयनेतारः 240 विधानसभासनेषु अथ च गुजरातस्य 12 प्रमुखनेतारः 33 विधानसभासनेषु निर्वाचनसभाः सम्बोधयिष्यन्ते। अस्मिन् भाजपेति दलस्य राष्ट्रियाध्यक्षः जेपी नड्डा, केन्द्रीय गृहमन्त्री अमित शाहः, हिमाचलप्रदेश असमयोः मुख्यमन्त्री अथ च अनेके अन्ये नेतारश्चापि सम्मिलिताः भविष्यन्ति। गुजरात राज्ये प्रथमचरणस्य विधानसभा निर्वाचन प्रचाराभियानं सजवं प्रवर्तते। अस्मिन् प्रचाराभियाने प्रमुख राजनैतिकदलानां मुख्यप्रचारकाः भागं गृहीतवन्तः। प्रथमचरणस्य कृते मतदानं डिसेम्बर मासस्य प्रथमे दिनाङ्के भविष्यति। अद्य भाजपादलस्य राष्ट्राध्यक्षः जेपी नड्डा गुजराते 4 जनसभाः सम्बोधयिष्यति। वित्तमन्त्री निर्मला सीतारमणः आगामि वित्तवर्षस्य केन्द्रीय वित्त संकल्पना पत्रम् अभिलक्ष्य
राज्यानां केन्द्रशासितप्रदेशानां च वित्तमन्त्रिभिः साकं केन्द्रीयवित्तसङ्कल्पनापत्रकीय सत्रात् प्राक् परामर्शोपवेशनस्य अध्यक्षतां नवम्बर मासस्य 25 दिनाङ्के विधास्यति। इतः प्राक् सीतारमणः सोमवासरे वित्तसङ्कल्पनापत्रकीय सत्रात् प्राक् प्रथम उपवेशनस्य समारम्भः कृतवती। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारमणवर्यया दृश्यश्रव्य संवादतन्त्रमाध्यमेन उपवेशनस्यास्य अध्यक्षता कृतासीत्, यत्र सा उद्योग जलवायु परिवर्तनक्षेत्रयोः हितधारकसमूहैः साकं विचारविमर्शं कृतवती। अस्य क्रमे निर्मला सीतारमणः अद्य कृषि प्रसंस्करणोद्योगस्य जनैः साकम् अथ च वित्तीयक्षेत्रस्य प्रतिनिधिभिः सह मेलिष्यति। वित्तवर्षस्य 23-24 वित्तसङ्कल्पनापत्रं फरवरी मासस्य प्रथमे दिनाङ्के केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः प्रस्तोष्यति इति सम्भाव्यते। रक्षामन्त्री राजनाथ सिंहः अद्यारभ्य कम्बोडियायाः द्विदिवसीययात्रायां भविष्यति। असौ आसियान समूहस्य रक्षामन्त्रिणां प्लस इत्युपवेशने अथ च भारत आसियान रक्षामन्त्रिणाम् उपवेशने अपि भागं ग्रहीष्यति। अनेन सहैव रक्षामन्त्री राजनाथ सिंहः सहभागिदेशानां रक्षामन्त्रिभिः सह द्विपक्षीय चर्चामपि करिष्यति। वार्तावधौ राजनाथ सिंहः रक्षा सहायकार्यविषयेषु पारस्परिकसम्बन्धान् अधिकं सुदृढं कर्तुं विभिन्नोपायेषु च चर्चां करिष्यति। रक्षामन्त्रिणः राजनाथ सिंहस्य अध्यक्षतायाम् अद्य प्रथमं भारत आसियान रक्षामन्त्रिणाम् उपवेशनं भविष्यति। तत्रैव असौ श्वः आसियान देशानां रक्षामन्त्रिणः सम्बोधयिष्यति। सः कम्बोडिया देशस्य प्रधानमन्त्रिणा सह अपि मेलिष्यति। इंडोनेशियायां भूकम्पकारणात् 62,100 जनाः मृताः, शतशः जनाः च व्रणिताः। भूकम्पस्य तीव्रता 6.5 इति मापितम्। ध्यातव्यम् अस्ति यत् यत्र भूकम्पः आगतः तत्र सघन जनसंख्या अस्ति, तथा च भूस्खलनस्य संभावना अपि वर्तते। 13,000 जनाः विस्थापिताः। विदेशमन्त्री डॉक्टर एस जयशंकरः इंडोनेशियायाः जावा देशे भूकम्पकारणेन प्राणहानिं सम्पत्तिहानिं च आलक्ष्य दुःखं प्रकटितवान्। असौ उक्तवान् यत् अस्मिन् संकटकाले भारतम् इंडोनेशियाया सह अस्ति। शोकसन्तप्त परिवारेभ्यः शोकं प्रकटयन् असौ व्रणितानां स्वस्थायै च कामनां कृतवान्। उपराष्ट्रपतिः जगदीप धनखडः कतरदेशस्य स्वद्विदिवसीययात्रावधौ ह्यः भारतीयसमुदायस्य जनैः सह संवादं कृतवान्। सः अवदत् यत् अद्य भारते प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे सामान्यनागरिकाणां कृते एतादृशाः योजनाः निर्मीयन्ते, याभिः भारतम् आगामिषु काले विश्वशक्तिः भविष्यति। सममेव तेनोक्तं यत् अद्य विश्वं विकासाय शान्त्यै च भारतं सर्वाधिकमहत्त्वपूर्णं मन्यते। स्वयात्रावधौ उपराष्ट्रपतिः शेख तमीम बिन हमद अल थानी इत्यनेन सह मिलितवान्। एतदतिरिक्तम् असौ नैकैः विश्वनेतृभिः सह अपि मिलितवान्। जगदीप धनखडः संयुक्तराष्ट्रमहासचिवेन एंटोनियो गुटेरेस इत्यनेन सह अपि मिलितवान्। गोवायाम् आयोजिते भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवे अभिनेतारम् अजय देवगन इत्येनं विशेषसम्मानेन सह सम्मानितम्। चलच्चित्र महोत्सवस्य उद्घाटन समारोहे अभिनेता कार्तिक आर्यनः अपि उपस्थितः आसीत्। भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवस्य उद्घाटन समारोहे अभिनेतारं मनोज वाजपेयी इत्येनमपि विशेष सम्मानेन सह सम्मानितम्। मनोज वाजपेयी चलच्चित्राणां विकासस्य विस्तारस्य च प्रशंसाम् अपि कृतवान्। कार्यक्रमे सेन्सर बोर्ड इति नियामक संस्थायाः अध्यक्षः गीतकारः च प्रसून जोशी उक्तवान् यत् एषः महोत्सवः भविष्यस्य चलच्चित्रमहोत्सवे परिवर्तितं भवति। अस्मिन् महोत्सवे युवकानां कृते उत्तमं मञ्चमपि उपलभ्यते।
फीफा पादकन्दुक विश्वचषकस्पर्धायाः द्वितीयदिनस्य प्रथमे द्वन्द्वे इंग्लैण्डदलेन ईरानदलं 6-2 इति अङ्कान्तरालेन पराजितम्। खलीफा इंटरनेशनल क्रीडाङ्गणे क्रीडिते द्वन्द्वे इंग्लैण्डदलेन प्रारम्भादेव आक्रामकक्रीडायाः प्रदर्शनं कृतम्। इंग्लैण्डदलं क्रीडायाः 35 निमिषे प्रथमोपलब्धिः प्राप्तः। तत्पश्चात् द्वितीयगोलकम् 8 निमिषान्तरे बुकायो साका अकरोत्। क्रीडायाः तृतीयगोलकमपि इंग्लैण्डदलेनैव कृतम्। क्रीडायाः द्वितीये अंशे इंग्लैण्डदलेन अन्ये 3 उपलब्धयः प्राप्तः, परं क्रीडायाम् ईरानदलेन गोलकद्वयमेव लब्धम्। सोमवासरे फीफा पादकन्दुक विश्वचषकस्पर्धायाः द्वितीये द्वन्द्वे नीदरलैण्डदेशः स्वीयाभियानस्य विजयेन शुभारम्भः कृतवान्। नीदरलैण्डदेशः इत्यनेन सेनेगलदलं 2-0 इति अङ्कैः पराजितम्। भारत न्यूजीलैण्ड देशयोर्मध्ये तृतीयः अन्तिमश्च T20 क्रिकेट द्वन्द्वः अद्य मध्याह्ने 12:00 नेपियरे भविष्यति। द्वन्द्वस्य साक्षात् प्रसारणम् आकाशवाण्याः FM गोल्ड समेत्य अन्येषु वाहिन्येषु अपि भविष्यति। त्रिस्पर्धात्मिकायाः श्रृङ्खलायाः प्रथमो द्वन्द्वः वृष्टिकारणात् निरस्तः जातः। द्वितीयश्च द्वन्द्वः भारतेन जितः। न्यूजीलैण्डदेशस्य दलनायकः केन् विलियम्सनः व्रणात् क्रीडायां क्रीडितुं न शक्ष्यति। तस्य स्थाने तु मार्क चैपमानः दले सम्मिलितः भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। लहलहाती फसल